अस्य श्रीसिद्धलक्ष्मीकवचमहामन्त्रस्य प्रजापतिऋषिः बृहती छन्दः पद्मालया स्वयं देवता सर्वसम्पत्ति सिद्धये जपे विनियोगः ध्यानम् सहस्रदलपद्मास्ताम् पद्मनाभप्रियां सतीं पद्मालयां पद्मवक्त्रां पद्मपत्राभलोचनां पद्मपुष्पप्रियां पद्मपुष्पतल्पादिशायिनीं पद्मिनीं पद्महस्तां च च स्मितां तां भजे मुदा ीं कमलवासिन्यै स्वाहा मे पातु मस्तके श्रीं मे पातु कपालं लोचने श्रीं स्त्रियै नमः ॐ श्रीं स्त्रियै स्वाहेति च कर्मयुग्मं सदावतु ॐ श्रीं ह्रीं क्लीं महालक्ष्मी स्वाहा मे पातु नासिकाम् ॐ श्रीं पद्मालयायै च स्वाहा दन्तं सदावतु ॐ श्रीं कृष्णप्रियायै स्वाहा दन्तं रन्ध्रं सदावतु ॐ श्रीं नारायणेशायै मम कण्ठं सदावतु ॐ श्रीं केशवकान्तायै मम स्कन्दं सदावतु ॐ श्रीं पद्मनिवासिन्यै स्वाहा नाभिं सदावतु ॐ ह्रीं स्त्रीं संसारमात्रे मम वक्षः सदावतु ॐ क्लीं श्रीं कृष्णकान्तायै स्वाहा पृष्ठं सदावतु ॐ स्त्रीं ह्रीं स्त्रीं स्त्रियै मम हस्तौ हस्तौस्तदावतु ॐ श्रीनिवासकान्तायै स्वाहा मम पादौ पादौस्तदावतु ॐ ह्रीं श्रीं क्लीं स्त्रियै स्वाहा सर्वाङ्गं मे सदावतु प्राच्यां पातु महालक्ष्मी राज्ञेयां कमलालया पद्मा मां दक्षिणे पातु नैऋत्यां श्रीहरिप्रिया पद्मालया पश्चिमे मां वायव्यां पातु श्रीस्वयम् उत्तरे कमला पातु ऐशान्यं सिन्धुकन्यका नारायणे सी पातुर्ध्व मधो विष्णुप्रियावतु सततं सर्वतः पातु विष्णुप्रणाधिकमा मम अस्य श्रीसिद्धलक्ष्मीकवचमहामन्त्रस्य प्रजापतिऋषिः बृहती छन्दः पद्मालया स्वयं देवता सर्वसम्पत्तिसिद्धये जपे विनियोगः ध्यानम् सहस्रदलपद्मास्ताम्, पद्मनाभप्रियाम् सतीम्, पद्मालयां पद्मवक्त्राम्, पद्मपत्राभलोचनाम् पद्मपुष्पप्रियां पद्मपुष्पतल्पादिशायिनीं पद्मिनीं पद्महस्तां च चस्मितां तां भजे मुदा ॐ ह्रीं कमलवासिन्यै स्वाहा मे पातु मस्तके श्रीं मे पातु कपालं लोचने श्रीं स्त्रियै नमः ॐ श्रीं स्त्रियै स्वाहेति च कर्मयुग्मं सदावतु ॐ श्रीं ह्रीं क्लीं महालक्ष्मी स्वाहा मे पातु नासिकाम् ॐ श्रीं पद्मालयायै च स्वाहा दन्तं सदावतु ॐ श्रीं कृष्णप्रियायै स्वाहा दन्तं रन्ध्रं सदावतु ॐ श्रीं नारायणेशायै मम कण्ठं सदावतु ॐ श्रीं केशवकान्तायै मम स्कन्दं सदावतु ॐ श्रीं पद्मनिवासिन्यै स्वाहा नाभिं सदावतु ॐ ह्रीं श्रीं संसारमात्रे मम वक्षः सदावतु ॐ क्लीं श्रीं कृष्णकान्तायै स्वाहा पृष्टं सदावतु ॐ श्रीं ह्रीं श्रीं स्त्रियै मम हस्तौ सदावतु ॐ श्रीनिवासकान्तायै स्वाहा मम पादौ सदावतु ह्रीं श्रीं क्लीं त्रियै स्वाहा सर्वाङ्गं मे सदावतु प्राच्यां पातु महालक्ष्मी राज्ञेयां कमलालया मां दक्षिणे पातु नैरृत्यां श्रीहरिप्रिया पद्मालया पश्चिमे मां पायव्यां पातु श्रीस्वयम् उत्तरे कमला पातु ऐशान्यं सिन्धुकन्यका नारायणे पातुर्ध्व मधो र्ध्वमधो विष्णुप्रियावतु सततं सर्वतः पातु विष्णुप्रणाधिकमा मम अस्य श्रीसिद्धलक्ष्मीकवचमहामन्त्रस्य प्रजापति ऋषिः बृहती छन्दः पद्मालया स्वयं देवता सर्वसम्पत्ति सिद्धये जपे विनियोगः ध्यानम् सहस्रदल पद्मास्तां पद्मनाभप्रियां सतीं पद्मालयां पद्मवक्त्रां पद्मपत्राभलोचनाम् पद्मपुष्पप्रियां पद्मपुष्पतल्पादिशायिनीं पद्मिनीं पद्महस्तां च तस्मितां तां भजे मुदा ॐ ह्रीं कमलवासिन्यै स्वाहा मे पातु मस्तके श्रीं मे पातु कपालं लोचने श्रीं स्त्रियै नमः ॐ श्रीं स्त्रियै स्वाहेति च कर्मयुग्मं सदावतु ॐ श्रीं ह्रीं क्लीं महालक्ष्मी स्वाहा मे पातु नासिकाम् ॐ श्रीं पद्मालयायै च स्वाहा दन्तं सदावतु ॐ श्रीं कृष्णप्रियायै स्वाहा दन्तं रन्ध्रं तदावतु ॐ श्रीं नारायणेशायै मम कण्ठं सदावतु ॐ श्रीं केशवकान्तायै मम स्कन्दं सदावतु ॐ श्रीं पद्मनिवासिन्यै स्वाहा नाभिं सदावतु ॐ ह्रीं श्रीं संसारमात्रे मम वक्षः सदावतु ॐ क्लीं श्रीं कृष्णकान्तायै स्वाहा पृष्टं सदावतु ॐ श्रीं ह्रीं श्रीं स्त्रियै मम हस्तौ हस्तौस्तदावतु ॐ श्रीनिवासकान्तायै स्वाहा मम पादौ पादौस्तदावतु ॐ ह्रीं श्रीं क्लीं स्त्रियै स्वाहा सर्वाङ्गं मे सदा सदावतु प्राच्यां पातु महालक्ष्मी राज्ञेयां कमलालया पद्मां दक्षिणे पातु नैरृत्यां श्रीहरिप्रिया पद्मालया पश्चिमे मां वायव्यां पातु श्रीस्वयम् उत्तरे कमला पातु ऐशान्यं सिन्धुकन्यका नारायणे सी पातुर्ध्व ऊर्ध्वमधो विष्णुप्रियावतु सततं सर्वतः पातु विष्णुप्रणाधिकमा मम अस्य श्रीसिद्धलक्ष्मीकवचमहामन्त्रस्य प्रजापति ऋषिः बृहती छन्दः पद्मालया स्वयं देवता सर्वसम्पत्ति जपे विनियोगः ध्यानम् सहस्रदलपद्मास्तां पद्मनाभप्रियां सतीम् पद्मालयां पद्मवक्त्रां पद्मपत्राभलोचनां पद्मपुष्पप्रियां पद्मपुष्पतल्पादिशायिनीं पद्मिनीं पद्महस्तां च च स्मितां तां भजे मुदा ॐ ह्रीं कमलवासिन्यै स्वाहा मे पातु मस्तके त्रीं मे पातु कपालं लोचने त्रीं स्त्रियै नमः ॐ स्त्रीं श्रियै स्वाहेति च कर्मयुग्मं सदावतु ॐ स्त्रीं ह्रीं क्लीं महालक्ष्मी स्वाहा मे पातु नासिकाम् ॐ श्रीं पद्मालयायै च स्वाहा दन्तं सदावतु ॐ श्रीं कृष्णप्रियायै स्वाहा दन्तं रन्ध्रं सदावतु ॐ श्रीं नारायणेशायै मम कण्ठं सदावतु ॐ श्रीं केशवकान्तायै मम स्कन्दं सदावतु ॐ श्रीं पद्मनिवासिन्यै स्वाहा नाभिं सदावतु ॐ ह्रीं स्त्रीं संसारमात्रे मम वक्षः सदावतु ॐ क्लीं श्रीं कृष्णकान्तायै स्वाहा पृष्ठं सदावतु ॐ स्त्रीं ह्रीं स्त्रीं स्त्रियै मम हस्तौ सदावतु ॐ श्रीनिवासकान्तायै स्वाहा मम पादौ सदा सदावतु ॐ ह्रीं श्रीं क्लीं स्त्रियै श्री स्वाहा सर्वाङ्गं मे सदा सदावतु प्राच्यां पातु महालक्ष्मी राज्ञेयां कमलालया பத்மா மாம் நைருத்யாம் பை பிரியா பத்மாலயா பச்சிமே மாம் உத்தரே கமலா ஐசான்யம் பாயவியா பூஸ் ஸ்ரீஸ்வயூ சிந்துக்காராயணேசி பூர்வ மதோ விஷ்ணு பிரியாவது सततं सर्वतः पातु विष्णुप्रणाधिकमा मम अस्य श्रीसिद्धलक्ष्मीकवचमहामन्त्रस्य प्रजापतिऋषिः बृहती छन्दः पद्मालया स्वयं देवता सर्वसम्पत्ति जपे विनियोगः ध्यानम् सहस्रदल पद्मास्तां पद्मनाभप्रियां सतीं पद्मालयां पद्मवक्त्रां पद्मपत्राभलोचनाम् पद्मपुष्पप्रियां पद्मपुष्पतल्पादिशायिनीम् पद्मिनीं पद्महस्तां च तस्मितां तां भजे मुदा ॐ ह्रीं कमलवासिन्यै स्वाहा मे पातु मस्तके श्रीं मे पातु कपालं लोचने श्रीं स्त्रियै नमः स्त्रीं स्त्रियै स्वाहेति च कर्मयुग्मं सदावतु ॐ स्त्रीं ह्रीं क्लीं महालक्ष्मी स्वाहा मे पातु नासिकाम् ॐ स्त्रीं पद्मालयायै च स्वाहा दन्तं सदावतु ॐ श्रीं कृष्णप्रियायै स्वाहा दन्तं रन्ध्रं सदावतु ॐ श्रीं नारायणेशायै मम कण्ठं सदावतु ॐ श्रीं केशवकान्तायै मम स्कन्दं सदावतु ॐ श्रीं पद्मनिवासिन्यै स्वाहा नाभिं सदावतु ॐ ह्रीं श्रीं संसारमात्रे मम वक्षः सदावतु ॐ क्लीं श्रीं कृष्णकान्तायै स्वाहा पृष्टं सदावतु ॐ स्त्रीं ह्रीं श्रीं स्त्रियै मम हस्तौ हस्तौस्तदावतु ॐ श्रीनिवासकान्तायै स्वाहा मम पादौ पादौस्तदावतु ॐ ह्रीं श्रीं क्लीं स्त्रियै स्वाहा सर्वाङ्गं मे सदा सदावतु प्राच्यां पातु महालक्ष्मी राज्ञेयां कमलालया पद्मा पद्मां दक्षिणे पातु नैरृत्यां श्रीहरिप्रिया पद्मालया पश्चिमे मां वायव्यां पातु श्रीस्वयम् उत्तरे कमला पातु ऐशान्यं सिन्धुकन्यका नारायणे सी पातु र्ध्वमधो विष्णुप्रियावतु सततं सर्वतः पातु विष्णुप्रणाधिकमा मम इति श्रीसिद्धलक्ष्मीकवचम् सम्पूर्णः